केशपाशद्रुता पिञ्चिका वितति सञ्चलन्मकरकुण्डलम् हारजालवनमालिका ललितमङ्गरागघनसौरभम् पीतचेलद्रुता काञ्चिकाञ्चितमुदञ्चदंशुमणिनूपुरम् रासकेली परिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुशमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले तपरिमण्डले अन्तरासकलसुन्दरी युगलमिन्दिरारमणसञ्चरन् मञ्जुलां तदनुरासकेलिमयि कञ्जनाभसमुपादधाः वासुदेव तव भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियति वेगतोतसुरमण्डली वेणुनादकृता तानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृततालमेलनमनोहरम् पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तने तललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन तुतपुष्पवर्षमलमन्मिषद्दिविशदां कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम् छिन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिभारमुकुलेक्षणाम् काचिदाचलितकुन्तला नवपटीरसारघनसौरभम् वञ्चनेन तव सञ्चुचुम्बभुजमुञ्चितोरुपुलकाङ्कुरम् कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य दधुरङ्गना किमुन सम्मदोन्मददशान्तरम् गानमीशविरतं क्रमेण किल वाद्यमेलनमपोरतम् ब्रह्मसम्मदरसाकुला सजसि केवलं ननु तुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोदसीमि भुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसंहृदितनिर्मलाङ्गनवघर्मलेश सुभगात्मनां मन्मथा सहनचेतसां पशुपयोषितां सुकृतचोदित तावदा कलितमूर्तिराजधितमारवीरपरमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीशननुसूरजापयसि चारुनामविहृतिं व्यताहम् काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनीरितिः यामिनीषु कलकामनीयकनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगिगम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह
पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि मां भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि माम् केशपा